नमस्कारः। अधुना अहं धराननगरतः इटहरी नगरं प्रति गच्छन् अस्मि। एतत् दृश्यं धरानस्य भोटेपुल इति क्षेत्रस्य वर्तते। धरानस्य वातावरणम् अतीव स्वच्छं रम्यं च प्रतीयते। एतत् धरानस्य बर्गाछी इति स्थानमस्ति। कोरोना कालेपि मार्गे यातायातस्य साधनानि अधिकानि दृश्यन्ते। जनाः स्वे स्वे कर्मणि तल्लीनाः दृश्यन्ते। इतस्ततः भ्रमन्तोऽपि दृश्यन्ते। अत्र भारवाहकानि साधनानि अपि दृश्यन्ते। अत्रैव पूर्वाञ्चल इन्जिनियरिंग कलेज इति शिक्षालयो वर्तते। इदं धरानस्य तीनकुने इति स्थानं वर्तते। इतः परं चारकोशे झाडी इति घनं वनं वर्तते। अस्मात् स्थानात् वनक्षेत्रं प्रारभ्यते। अत्र वामभागे शनिमन्दिरम् अस्ति। अत्र शनिवासरे विशेषतः शनिदेवस्य पूजा विधीयते। धरानतः इटहरी 30 किलोमीटर दूरं वर्तते। अत्र अधिकं तु वनक्षेत्रं वर्तते।
दृश्यते अन्यस्मिन् समये जलं न भवति। अस्य स्थानस्य वामभागात् पान्बारी स्थानं गन्तुं शक्यते। अधुना वनक्षेत्रं समाप्तं सञ्जातम्। अधुना तरहरा क्षेत्रम् आगतम् अस्ति। अत्र पुनर्निर्मिता मार्गा अतीव सुन्दरा प्रतीयन्ते। अत्र विपुलै मार्गै यातायात साधनानां कृते सौकर्यं सञ्जातमस्ति। तरहरा क्षेत्रस्य इदं दृश्यम् अतीव मनोहरं रम्यं च प्रतिभाति। अत्र दृश्यमाणैः मार्गैः इदं स्थानं विदेश इव प्रतिभाति। अधुना अहम् इटहरी नगर्या हलगढा इति क्षेत्रं सम्प्राप्तम्।
अस्मात् एव स्थानात् अहं स्वकीयं गृहं प्रति गच्छन् अस्मि। अस्मात् स्थानात् पश्चिमक्षेत्रस्य मार्गम् अवलम्ब्य अहम् अग्रे गच्छन् अस्मि। इदं स्थानम् अपि अतीव रमणीयम् अतीव रम्यं वर्तते। अधुना सूर्यः अपि अस्तं गतः प्रतीयते। आवासस्य कृते इदं क्षेत्रम् अपि अतीव समुचितं प्रतीयते। अस्मिन् क्षेत्रे प्रतिदिनं नवीनानि गृहाणि वर्धमानानि सन्ति। अधुना अस्मद् गृहं प्राप्तं। धन्यवाद। नमो नमः।